प्रजा सुखे सुखम राज्ञः प्रजानां च हिते हितम् नात्म प्रियम हितम राज्ञः प्रजानां तु प्रियम हितम। हिताहित विवेक वर्धकाः सुख संस्कृति समीक्षकाः अयि वार्तावली वीक्षकाः। राज्ञां प्रजानां च हितादि विषये सर्वदा आकांक्षा भाव संभृताः चिंतनशीलाः संस्कृत संवर्धकाः प्रियदर्शकाः। संबद्धं संस्कृत रस महिमानं पुनः पुनः प्रसारयितुं भवत्सम्मुखम् आगताः वयम्। अहमस्मि नारायण दत्तः स नमः उपस्थितः एषः। अहं च एषः गवीषद् द्विवेदी संस्कृत सेवकान् प्रति प्रणतिपातं प्रस्तोतुं सिद्धः नमस्करोमि भवतः सर्वान्। दर्शकाः, अद्यतन्यां वार्तावल्यां वयं प्रस्तोतुं सिद्धाः यत् कथमिव संस्कृतज्ञानगरिम्णा संभृताः चिन्तनशीलाः अमात्याः सचिवाः परामर्शकाः वा प्रशासनं प्रभावयन्ति इति। एतत्तु वयं संस्कृतसंसारानुगुणमेव अद्य प्रस्तोतुं सिद्धाः, यस्य प्रारम्भं कुर्मः अर्थसम्पदानाम् अवाप्तये प्रयासप्रशंसाप्रतिपादकेन एतेन हि सुभाषितेन। अनुत्थाने ध्रुवो नाशः प्राप्तस्यानागतस्य च प्राप्यते फलमुत्थानात् लभते चार्थसम्पदम्। उद्यम के अभाव में विद्यमान एवं भविष्य में मिल सकने वाली धन संपदा का गर्त में मिलना अवश्यंभावी है। सतत प्रयास और उद्यम में संलग्न रहने पर ही सुखद फल और वांछित संपन्नता की प्राप्ति हुआ करती है। In the absence of effort, the existing and potential wealth is inevitably lost. Only through continuous effort and enterprise can favorable results and desired success be attained. शोभनम नूनम अनुत्थानम अतिरिच्य सर्वदैव उत्थानमेव आश्रयणीयम अस्माभिः। सत्यं प्रयासानां साहित्यं राहित्यं वा प्रभावयति अस्मदीयं साफल्यमपि। तर्हि सप्रयासं ज्ञानार्जन पुरस्सरं सफलतां समर्जितुं सम्प्रति सरामः अधुना प्रत्यग्रस्वभावाः प्रवाहि वार्ताः प्रति। प्रधानमंत्री नरेंद्र मोदी नाइजीरिया ब्राजील गयाना इति देशत्रयस्य आधिकारिकयात्रां सम्पादितवान्। ब्राजील देशे वेदमन्त्रोच्चारपूर्वकं च जातं तदीयं स्वागतं। तावत् प्रधानमन्त्रिणे मोदिने देशान्तराणां सर्वोच्च सम्माननमपि आप्तम्। यात्रावधौ अनेकेषां देशानां राष्ट्रप्रमुखैः समं द्विपक्षस्तरीयां मन्त्रणां कृतवान् असौ। ब्राजील देशे आयोजिते G20 इत्याख्ये शिखर सम्मेलने प्रधानमन्त्री मोदी सहभागितां कृतवान्। विविधसत्रेषु भारतीयं पक्षम् उपस्थापयन् असौ अनेकासां वैश्विकसमस्यानां समाधानमपि तत्र ख्यापितवान्। हैदराबाद नगरे लोकमंथन कार्यक्रमस्य उद्घाटन सत्रं समबोधयत् राष्ट्रपतिपदासीना द्रौपदी मुर्मुः। भारत संस्कृतिं प्रशंसन्ति राष्ट्रियैक्य भावनया एव वयं संघटिताः स्मः इत्युक्तवती असौ। भारतस्य रक्षामन्त्री राजनाथ सिंहः लाओ PDR इत्याख्ये देशे एकादशे विशिष्टे आसियान रक्षामन्त्री सम्मेलने भागं गृहीतवान्। सम्मेलनस्य उद्देश्यम् आसियान देशैः सह द्विपक्षस्तरीयं रक्षा सहयोगाधिक्य संवर्धनम् आसीत्। देशस्य राजधान्यां नवदिल्ल्यां वायु प्रदूषण दुस्थितिम् आलक्ष्य वादश्रवणे सति शीर्षन्यायालयेन दिल्ली प्रशासनं भृशं तर्जितम्। दिल्ली प्रशासनस्य श्रेणीकृत प्रतिक्रियापरकार्याचरण योजनायाः चतुर्थस्तरस्य प्रवर्तनपद्धत्या न्यायालयः असन्तुष्टः। प्रयागराजे महाकुम्भायोजनपराः सज्जताः तीव्रगत्या सन्ति प्रवर्तमानाः। महाकुम्भाय उत्तरप्रदेशप्रशासनं सर्वथा अस्ति सन्नद्धम्। एतस्मिन् क्रमे सार्धैकगुणिताधिकानां श्रद्धालूनाम् आगमनं प्रयागराजे सम्भाव्यते। भारतेन महिलावर्गीया एशियन चैंपियंस ट्रॉफी इत्याख्या हॉकी प्रतियोगिता जिता। भारतीय महिला दलेन चीनदेशीयं दलं पराजित्य एषा प्रतियोगिता जिता इति विशेषः। 11 गोलाङ्ककर्त्री दीपिका प्रतियोगितायाः विशेषक्रीडिका संवृत्ता।
लोकसेवा प्रसारिकया प्रसारभारत्या स्वकीयः ओवर द टॉप किं वा OTT इत्याख्यः मञ्चः वेव्स इति नाम्ना सम्प्रवर्तितः। भारतीयां ताराष्ट्रिय चलच्चित्रमहोत्सवे OTT इत्येतस्य मञ्चस्य जातं प्रवर्तनम्। दर्शकाः, कार्यक्रमारम्भे सूचितमासीत् अस्माभिः प्रशासने संस्कृतप्रियाणाम् अमात्यानां प्रभावविषयविशेषे। दर्शकाः, संस्कृतप्रियाणाम् अमात्यानां विषये साधारणतः श्रुतं भवति अस्माभिः कथादिषु एव एतेषु दिवसेषु, परन्तु दृष्ट्या एतेषु दिवसेषु अपि लब्धः आसीत् भारतेन संस्कृतभक्त्या सम्प्रेरितः राष्ट्रशक्तेः संवर्धकः अर्थशास्त्रदक्षः च अमात्यविशेषः। परमेवं विधः संस्कृतप्रियः आधुनिकः अमात्यविशेषः दैवेन अचिराद् एव दिवङ्गमितः। आयान्तु तमेव संस्कृतनिष्ठम् अमात्यम् आलक्ष्य श्रद्धाञ्जलिपरं वृत्तविशेषम् एतं पश्यामः। भारतीया वैश्विकी प्रतिष्ठा सततं समभ्यवर्धत अभिवर्धते च संस्कृत वाङ्मय वैभव संयुतेन सर्वविध सांस्कृतिक गौरवेण। संस्कृत वाङ्मय वैभवे अपि विशिष्य रामायण महाभारत भगवद्गीता पुराणादीनां माध्यमेन यदर्थं सदैव स्मर्यन्ते एतत् क्षेत्र सम्बद्धाः कृतभूरिश्रमाः पारम्परिकाः आधुनिकाः च जनाः। तेषु जनेषु पद्मश्रिया समलङ्कृतः विशिष्टः अर्थशास्त्रज्ञः महाभारतपुराणादीनाम् आङ्ग्लभाषीय भावसर्जकः प्रथितः अनुवादकः च आसीत् डॉक्टर बिबेक देबरॉयवर्यः। आसीदेतदर्थं यतः शिलाङ्ग् नगरे लब्धजन्मा 69 वर्षदेशीयः आधुनिकेभ्यः व्यासप्रतिमूर्तिरूपः असौ अचिराद् दिवं प्रयातः। तस्मै श्रद्धाञ्जलिं समर्पितवन्तः देशस्य राष्ट्रपतिः, प्रधानमन्त्री, अन्ये च स्वनाम प्रतिष्ठादिधन्याः नीतिनियन्त्रिवरेण्याः। I think not only he's worked on economics or translating various scriptures, but day-to-day administrative activity also, his contribution was immense. श्री विवेक देबरॉय की ये खासियत थी कि उन्होंने पारंपरिक और आधुनिक को जिस तरीके से एक साथ लाके हमारे आधुनिक अर्थनीतियों में उसका जो असर पड़ा उसका वो तो बहुत सराहनीय है ही, लेकिन जिस तरीके से उन्होंने एक पूरे पीढ़ी के अर्थशास्त्रियों को मेरे पीढ़ी के अर्थशास्त्रियों को जिस तरीके से उन्होंने मेंटरशिप दिया, श्री विवेक देबरॉय का जो उनका जो कंट्रीब्यूशन है वो सालों तक याद रखा जाएगा। वस्तुतः प्रधानमन्त्र्यार्थिक परामर्श परिषदः अध्यक्षः आधुनिक पारंपरिक वर्ग मूर्धन्यः श्रेष्ठः च अर्थशास्त्री सन् विवेक देबरॉय वर्यः स्वयं संस्कृत विज्ञः अपि आसीत्, यः अनुवादमात्रं संस्कृतं नावगच्छति स्म, प्रत्युत यथा संभवं संस्कृत प्रयोगे आसीत्, सर्वथा श्रद्धान्वितः अपि। सः संस्कृतस्य भाषी आसीत्। संस्कृतेन सरलतया सहजतया शुद्धतया सः वदति स्म, भाषते स्म। संस्कृतपण्डितानां मध्ये सः संस्कृतेनैव वदति स्म। विवेकोऽयं दिवं व्यातः देवराजस्य सन्निधिं, देवराय, हि वास् देवराय, देवराजस्य सन्निधिं अमात्यत्वं नरेन्द्रस्य सुरेन्द्राय समर्पितम्। नूनं विश्वव्यापि भारत वैभवं पुनः प्रतिष्ठापयितुं प्रयासरतेषु संस्कृतविद्वत्सु संस्कृतस्निग्धेषु अनुवादकेषु च दिवङ्गतस्य देबरॉय वर्यस्य अत्यन्तं विशेषयोगदानं सर्वैः स्मरिष्यते। आधुनिक प्रसिद्धार्थशास्त्रित्वेन अतिव्यस्तः सन् अपि असौ संस्कृते स्निग्धमनाः ससमर्पणं रामायण महाभारतादीनाम् एव अनुवादकार्ये विश्रान्तिं नानुभूतवान्। वस्तुतः तेन ततः पुराणगतानां व्यापक सांस्कृतिक निधीनाम् अपि वैशिष्ट्यम् आधुनिकान् यावत् प्रापयितुं स्वीय विशेषानुवाद कर्मकौशलेन संस्कृतवाङ्मयस्य अमूल्यरिक्थानां प्रासङ्गिकता प्रतिपादिता।
ततः च विशेषतः महाभारतपुराणादयः ग्रन्थाः तु तेन कृताः युगातीताः। सः अर्थशास्त्री आसीत्, सः पौराणिकः आसीत्, साहित्यिकः आसीत्, अनुवादकः आसीत्। He had third eye to read the core of Indian texts. As he explained about his own experience of ancient Indian texts, he followed Ekalavya Marga. He had never a guru for him. He himself was guru for him. Just 2 months ago, when I met him, I asked him, "How do you find time for all this?" He said, "I only find time for this." अवश्यम आधुनिकी संततिः पारंपरिकैः संस्कृत संस्कृतिगत गूढतत्त्वजाते विवेकदेवरायवर्यस्य विशेषानुवादकर्मणा भवेत् सदा सर्वदा सर्वथा च उपकृता। किं वा अर्थशास्त्रपण्डितः संस्कृतज्ञानमण्डितः च असौ विवेकविवेकः कीर्तिशेषः अशेषः सन् सर्वान् चिरं यावत् जागरयितुं समर्थः। नूनं जयन्ति ते सुकृतिनो रससिद्धाः कवीश्वराः नास्ति येषां यशः काये जरा मरणजं भयम्। नारायणदत्तमिश्र विहितं वार्तावली वृत्तं डीडी न्यूज़। दिवं प्रयातः यशसा जीवेत् सर्वदा डॉक्टर विवेक देवराय वर्यः। विभावयामि अर्थशास्त्रेण समं संस्कृते स्निग्धमनाः असौ कम आधुनिकं जनं न प्रेरयेत्। उचितमेव उच्यते, यतः कः दिवसेषु एषु प्राप्यते पारंपरिकाधुनिकार्थशास्त्र पारावारिणः विवेक देवराय वर्य सदृशः। संस्कृत समीक्षकाः न दर्शकाः, वस्तुतः आधुनिकान् एव विशेषतः संस्कृत संस्कृति माहात्म्यम् अवगमयितुं तेन महाभारतादिनैकग्रन्थानां साङ्ग्लम् अनुवादकार्यं विहितम्। एतेन एव श्रेष्ठजनेन सर्वदा स्मरणीयताङ्गतेन डॉक्टर विवेक देवराय वर्येण सह साधितं विशिष्टं प्रायः संस्कृतपरं संवादं पुनरपि सश्रद्धं तावत् दर्शयामः वयम्। भारत सर्वकारान्तर्गतस्य नीति इत्यायोगस्य आर्थिक परामर्शदातृमण्डलीयम् अध्यक्षं निर्वहतः धीमतः डॉक्टर विवेक देवराय वर्यस्य वार्तावल्यां पुनरपि स्वागतम्। नमो नमः। महोदय, भवान् वार्तावल्याः ऐतिहासिकः प्रथमः त्रिज्या प्रभागीया तिथिरपि वर्तते, तस्मात् मम अयम् आदिमः प्रश्नः। प्रथमाङ्कात् वर्षत्रयाङ्कं यावत् इदानीं यावत् प्रसारिता या वार्तावली वर्तते तस्याः समीक्षा कथं विधास्यते भवता? मम अधिकारः नास्ति यत् अहं वदामि। यदि व्याकरणदोषा त्रुटिः भविष्यति तर्हि क्षम्यताम्। वार्तावली में न्यूज़ संपर्कित जो विषय है वो जो बाकी चर्चा है उससे अलग होना चाहिए, दोनों को एक साथ जोड़ना नहीं चाहिए। कहने का मतलब ये है आधा घंटा न्यूज़ हो, साक्षात्कारादीनां आधा घंटा बाकी जो हो, और वार्तावली जो है हर रोज़ हो प्रत्यह, और थोड़ा सा प्राइम टाइम में। अचिरादेव वर्तते भवता अनूदितं महाभारतस्य आङ्ग्लं संस्करणं। तत्र किमस्ति वैशिष्ट्यं, नाम किं वर्तते नावीन्यं? जनाः चिन्तयन्ति यत् महाभारतस्य बहवः समग्र अनुवादाः ग्रन्थाः सन्ति। त्रयः एव समग्र अनुवाद ग्रन्थाः उपलभ्यन्ते। द्वे ऊनविंशतमे शताब्दे अन्तिमभागे किशोरी मोहन गंगोली महोदय च मन्मथनाथ दत्त च महोदय कृतवन्तौ। मम कृत अनुवादग्रन्थ तृतीयः। इदानीं युवकाः युवतयः च आङ्ग्लभाषायां वदन्ति, पठन्ति च।
मन्ने आंग्ल भाषायां अनुवादं आवश्यकम्। अस्तु अस्तु अवश्यम्। अतः एतत् प्रयत्नं। महाभारतस्य विषये एका प्रसिद्धिः वर्तते, यदिहास्ति तदन्यत्र यन्नेहास्ति न तत् क्वचित् इति। भवान् अर्थशास्त्री अपि, तस्मात् अर्थशास्त्रस्य तत्र केचन प्रमुखाः विषयाः भवता पुनरपि अधिगताः स्युः। आप जो महाभारत से श्लोक कोट कर रहे हो, मैं तो कहूँगा वो इवन मोर एप्लीकेबल है पुराणों के लिए, क्योंकि ये इकट्ठा इतिहास पुराण है। पंचम वेद हमारे जो डिस्क्रिप्शन है, इनमें 3 अलग अलग गोष्ठी का 3 अलग अलग रोल हुआ करता था। एक तो राजा का धर्म, राजधर्म। आजकल राजा का मतलब है सर्वकार, और हम सरकार से बहुत सारे कुछ अपेक्षा रखते हैं। सब कुछ सरकार को करना चाहिए। उस जमाने में राजा का काम बहुत ही सीमित हुआ करता था। इंटरनल सिक्योरिटी, एक्सटर्नल सिक्योरिटी यानी कि डिफेंस, डिस्प्यूट रेजोल्यूशन, प्रॉपर्टी राइट्स, बस। बाकी सब काम और कोई करते थे। जैसे कि गृहस्थ, मेरा काम है अर्थ उत्पादन करना विद इन द बाउंड्रीज ऑफ द लॉ, मगर वो पंच यज्ञ जो है वो हमें करना चाहिए। और वो मुझे करना चाहिए इसलिए नहीं क्योंकि वो किसी ने मेरे सिर के ऊपर कॉर्पोरेट सोशल रिस्पॉन्सिबिलिटी का डंडा घुमा रहा है, मुझे करना चाहिए क्योंकि वो मेरा स्वधर्म है। उसी तरह ऊपर राजा, नीचे गृहस्थ और बीच में कम्युनिटी। बहुत सारे कुछ ऐसे थे जो कम्युनिटी करते थे, जैसे कि अनफेयर ट्रेड प्रैक्टिसेस, रेस्ट्रिक्टिव बिजनेस प्रैक्टिसेस। उस ज़माने में कंपटीशन कमीशन ऑफ इंडिया नहीं हुआ करता था, ज़रूरत नहीं थी, आवश्यक नहीं थी। कम्युनिटी अपने आप टू डू इट। स्किल डेवलपमेंट वही करते थे, एमआरपी वही करते थे। ये जो है हम बिल्कुल भूल चुके हैं। साम्प्रतिकी या करव्यवस्था वर्तते, तस्याः करव्यवस्थायाः आधारः पूर्वतनाः अस्मदीयाः संस्कृतग्रन्थाः वर्तन्ते इति संस्कृतज्ञानां वर्तते कश्चन सिद्धान्तविशेषः। तर्हि भवान् तु भारतसर्वकारस्य अर्थशास्त्री, संस्कृतेपि भवान् स्नेह्यति, तस्मात् भवतः अपेक्षया कः उत्तरितुं शक्नुयात् एतस्य सत्यता विषये? टुडे व्हाट इज द टैक्स जीडीपी रेशियो as tax national income ratio of union government plus states? आज 17% है। तब क्या हुआ करता था? The king collected 1/6। 1/6 लगभग क्या है? वही है 17%। तब भी 17% हुआ करता था, आज भी 17% है। आज हम ज़्यादा कुछ टैक्स नहीं दे रहे हैं, मगर आज हम डिमांड बहुत कुछ कर रहे हैं। हमें अपने जो करना चाहिए वो करते नहीं है। भवान् ट्विटर इत्यादि सामाजिकान्तर्जालफलकेषु अपि संस्कृतस्य प्रयोगं कदाचित् करोति? कदाचित् हाँ, करोति भवान्। पुनश्च तत्र संस्कृतस्य ये अनुरागिणः अन्ये वर्तन्ते, तेपि भवतः ट्वीट् इत्यादिकं दृष्ट्वा उत्साहिनः भवन्ति। ईदृशं समग्रं संस्कृतानुभवं कृपया अस्मत् समक्षमपि पुरस्करोतु इति। संस्कृत जो है ये हमारा संस्कृति है। संस्कृत का बहुत ज़्यादा प्रसार होना चाहिए, जिसमें वार्तावली भी एक उपादान है। और ये करने के लिए वी नीड टू गेट रीड ऑफ दिस मिथ, और मैं मिथ ही कहूँगा, दैट संस्कृत इज़ अ डेड लैंग्वेज। It is not a dead language. It is a language that is alive. Sanskrit becomes a third language or a fourth language. इसका मतलब ये नहीं है कि लोग संस्कृत नहीं जानते हैं, but the census figure will not show it. भवान् वर्तते बहुव्यस्तः भारतस्य अर्थशास्त्रित्वेन, तथापि संस्कृताय भवतः पार्श्वे वर्तते समयः। तर्हि संस्कृतसाहित्ये भवता किं किम् अधीतम् इदानीं यावत् स्वरुच्यनुसारं? संस्कृत विषय में तो कुछ ना कुछ पढ़ता रहता हूँ, मगर संस्कृत में क्योंकि मेरा अगला अनुवाद जो है, मेरी इच्छा है कि 18 पुराण का मैं अनुवाद करूं। आई एम नाउ रीडिंग द मार्कंडेय पुराण। मार्कंडेय पुराण इज वेरी पॉपुलर विदाउट पीपल रियलाइजिंग इट इन द ईस्टर्न पार्ट्स ऑफ इंडिया,
because the entire basis for Durga Puja and Chandi, this is the Markandeya Purana. भवान् सङ्गीतेऽपि स्निह्यति, अर्थात् छन्दसि अपि भवतः तत्र प्रसक्तिः वर्तते इति ज्ञातवान् अस्मि। तर्हि छन्दः विषयम् आधृत्य वा संस्कृतभाषायाः कथं विकासः स्यात् इत्यपि तत्र अवधारणा भवता विकसिता काचित्? प्रलय पयोधि जले धृतवानसि वेदं विहितवहित्रं चरित्रम अखेदम. This is Jayadev. Before that, rhyming was not important. So what was important was Chanda. And Chanda is important because I think for all Indians, Chanda, singing, music, dance, it is deeply, deeply ingrained. One of the most common Chandas is of course Anushtup. Anushtup is 8 aksharas each line and a combination of Laghu Guru. And Anushtup is everywhere, Itihas, Puran, everywhere it is there. Vakra, Tunda, Mahakaya, Surya, Koti, Samaprabha, 8. हम ये छंद को क्यों नहीं इस्तेमाल करते संस्कृत सिखाने के लिए? मुझे समझ में नहीं आता है। नहीं, वो पहले वो विभक्ति टेबल्स पढ़ लो, किस लिए? महाशय, साक्षात्कारार्थं संस्कृतार्थं च अपेक्षितसमयं प्रदातुं भवते अर्थशास्त्रिणे समर्पयामि सकार्तज्ञं धन्यवादं। धन्यवादः, पुनर्मिलामः। अतीव ज्ञानवर्धकः चेतः प्रसादकः च आसीत् संवादः एषः। अधुना तु दर्शकाः, वार्तावल्यां समयः जायमानः अस्ति संस्कृतसङ्गीतनिर्झर्याः प्रस्तुतेः। तर्हि समयानुगुणम् अग्रे सरामः, पश्यामः, शृणुमः च संस्कृतसङ्गीतनिर्झर्याः प्रस्तुतिम् एताम्। वेदवेदान्तन्यायधर्मशास्त्रमण्डितम् उपनिषत्पुराणसहितपाणिनीयसंस्कृतम्। वेदवेदान्तन्यायधर्मशास्त्रमण्डितम् उपनिषत्पुराणसहितपाणिनीयसंस्कृतम्। व्यासभासकालिदासहर्षमाघनिर्मितम्। व्यासभासकालिदासहर्षमाघनिर्मितम्। देवदेव्यवाङ्मयं भवतु विश्वमङ्गलं। संस्कृतेन संस्कृतं पाठयामो वयं। दीपकेन दीपकं दीपयामो वयं। संस्कृतेन संस्कृतम्। सुमधुरकण्ठस्वरसंयुतं सुगीतं ह्येतत्। दर्शकाः तावत् एतेन सहैव सम्पन्नतां याति अद्यतनी वार्तावली इति सूचयामः। अग्रिमे सप्ताहे पुनरपि आयास्यति वार्तावली। परम् एतन्मध्ये स्वीयां प्रतिक्रियां प्रेषयितुम् अस्मदीयम् अन्तर्जालपरं सङ्केतादिकं जानीयुः एव भवन्तः इति सविश्वासं हृदि सन्धारयामः वयम्। अस्तु, सम्प्रति विना विलम्बम् अनुज्ञापनीयाः भवद्भिः वयं वार्तावलीयाः। तावत् सर्वदा शिवङ्करः शुभङ्करः च संसरतु सर्वतः अहरहः। स्वीकुर्वन्तु पुनर्नो नमः। लोकभाषा भवेत् सुरगिराव्रतमिदं। सर्वलोकहितकरं वाङ्मयं शुभकरम्। लोकभाषा भवेत् सुरगिराव्रतमिदं। सर्वलोकहितकरं वाङ्मयं शुभकरम्। सुरगिरा वैभवेन भवतु धन्यजीवितम्। सुरगिरा वैभवेन भवतु धन्यजीवितम्। वैश्विको गुरुरयं भवतु नो भारतं। संस्कृतेन संस्कृतं पाठयामो